अथाष्टनवतितमः सर्गः। महोदरे तु निहते महापार्श्वो महाबलः सुग्रीवेण समीक्ष्याथ क्रोधात् संरक्तलोचनः अङ्गदस्य च मूम् भीमाम् क्षोभयामास मार्गणैः सवानराणाम् मुख्यानामुत्तमाङ्गानि राक्षसः पातयामास कायेभ्यः फलम् वृन्तादिवानिलः केषाञ्चिदिषुभिर्बाहूंश्चिच्छेदाथ स राक्षसः वानराणाम् सुसंरब्धः पार्श्वम् केषाञ्चिदाक्षिपत् तेऽर्दिता बाणवर्षेण महापार्श्वेन वानराः विषादविमुखाः सर्वे बभूवुर्गतचेतसः निशम्य बलमुद्विग्नमङ्गदो राक्षसार्दितम् वेगम् चक्रे महावेगः समुद्र इव पर्वसु आयसम् परिघम् गृह्य सूर्यरश्मिसमप्रभम् समरे वानरः श्रेष्ठो महापार्श्वेऽन्यपातयत् स तु तेन प्रहारेण महापार्श्वो विचेतनः ससूतस्यन्दनात् तस्माद्विसञ्ज्ञश्चापतद्भुवि तस्यर्क्षराजस्तेजस्वी नीलाञ्जनचयोपमः निष्पत्यसु महावीर्यः स्वयूथान्मेघसन्निभात् प्रगृह्य गिरिशृङ्गाभाम् क्रुद्धः स विपुलाम् शिलाम् अश्वाञ्जघान तरसा बभञ्जस्यन्दनम् च तम् मुहूर्ताल्लब्धसंज्ञस्तु महापार्श्वो महाबलः अङ्गदम् बहुभिर्बाणैर्भूयस्तम् प्रत्यविध्यत जाम्बवन्तम् त्रिभिर्बाणैराजघानस्तनान्तरे वृक्षराजम् गवाक्षम् च जघान बहुभिः शरैः गवाक्षम् जाम्बवन्तम् च स दृष्ट्वा शरपीडितौ जग्राह परिघम् घोरमङ्गदः क्रोधमूर्च्छितः तस्याङ्गदः स रोषाक्षो राक्षसस्य तमायसम् दूरस्थितस्य परिघम् रविरश्मिसमप्रभम् द्वाभ्याम् भुजाभ्याम् सङ्गृह्य भ्रामयित्वा च वेगवत् महापार्श्वस्य चिक्षेपवधार्थम् वालिनः सुतः स तु क्षिप्तो बलवता परिघस्तस्य रक्षसः धनुश्च सशरम् हस्ताच्छिरस्त्राणम् च पातयत् तम् समासाद्य वेगेन वालिपुत्रः प्रतापवान् तलेनाभ्यहनत्क्रुद्धः कर्णमूले सकुण्डले स तु क्रुद्धो महावेगो महापार्श्वो महाद्युतिः करेणैकेन जग्राह सुमहान्तम् वरश्वधम् तम् तैलधौतम् विमलम् शैलसारमयम् दृढम् राक्षसः परमक्रुद्धो वालिपुत्रेऽन्यपातयत् तेन वामांसफलके भृशम् प्रत्यवपातितम् अङ्गदो मोक्षयामास सरोषः स परश्वधम् स वीरो वज्रसङ्काशमङ्गदो मुष्टिमात्मनः संवर्तयत्सु सङ्क्रुद्धः पितुस्तुल्यपराक्रमः राक्षसस्य स्तनाभ्याशे मर्मज्ञो हृदयम् प्रति इन्द्राशनिसमस्पर्शम् समुष्टिम् विन्यपातयत् तेन तस्य निपातेन राक्षसस्य महामृधे पफालहृदयम् चास्य सपपातहतो भुवि तस्मिन् विनिहते भूमौ तत्सैन्यम् सम्प्रचुक्षुभे अभवच्च महान् क्रोधः समरे रावणस्य तु वानराणाम् प्रहृष्टानाम् सिंहनादः सुपुष्कलः स्फोटयन्निव शब्देन लङ्काम् साट्टालगोपुराम् सहेन्द्रेणेव देवानाम् नादः समभवन्महान् अथेन्द्रशत्रुस्त्रिदशालयानाम् वनौकसाम् चैव महाप्रणादम् श्रुत्वा सरोषम् युधि राक्षसेन्द्रः पुनश्च युद्धाभिमुखोऽवतस्थे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 98तमः सर्गः।